ॐ नमश्चण्डिकायै मार्कण्डेय उवाच। ॐ यदि गुह्यं परमं लोके सर्वरक्षाकरं नृणाम् यन्ने कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाचस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तक्षिर्नो तक्षिर्नोऽस्म महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुसुमाण्डेति चतुर्थकम् पञ्चमं स्कन्धमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रि महागौरीति चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाः प्रतिकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणेव महात्मना। अग्निना दक्षिमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भार्यार्थाः शरणं गताः। न ते संयायते किञ्चित् शुभं रणसङ्कटे नापदं तस्य पश्यामि सुखदुःखभयं नहि। येस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां न स्मरन्ति देवेशि रक्षसे तां न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी विशारूढा स्तोमारी सखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता करिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोग समन्विता नानाभरण सौभाग्य नानारत्नोपशोभिता। दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुपाशमेव च कुंथायुधं त्रिशूलं च सारङ्गमायुधमोत्तमम्। दैत्यानां देहनाशाय भक्तानां भवाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वे। नमस्तेस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी। त्राहि मां देवी दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रियाग्नेयामग्निदेवता दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी प्रत्यच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदेच्यां पातु कौमारी यस्यानां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् हस्ताद् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिने रक्षेतु मूर्धिनरे व्यवस्थिता मालाधरी ललाटे च भूर्वे भूर्वो रक्षेत यशस्विनी त्रिनेत्रा च भूर्भुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयोद्वारवासिनी कपोलो कालिका रक्षेत कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती।
दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकाङ्ग नलिकुवरी अस्कन्धयो खड्गनी रक्षेद् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गिलीषु च नखाक्षूलेश्वरी रक्षेत कुक्षो रक्षेत कुलेश्वरी अस्तनो रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभो च कामिनी रक्षेद गुह्यं गुह्येश्वरी तथा पूतना कामिका मेड्डङ्गुदे महिषवाहिनी कण्ठ्यां भगवती रक्षे जानुनि विन्ध्यवासिनी जङ्गे महाबला रक्षेत सर्वकाम प्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलीषु श्रीरक्षेत पादारस्थलवासिनी नखान् द्रंसटां कराली च केशांस चैवोध्वरकेशिनी रोमकूपेषु कौबेरी पचङ्गागीश्वरी तथा रक्तमज्जावशामाशान्यै स्थितवेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिहस्तदा ज्वालामुखी नखज्वालामभेदा भेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां क्षत्रेश्वरी तथा अहंकारं मनो बुद्धिं रक्षेन मे धर्मधारिणी प्राणापानो तथा व्यानमूदानां च शमानकं वज्रहस्ता च मे रक्षेत प्राणं कल्याण शोभना रसे रूसे च गन्धे च शब्दे स्पर्शे च योगिने सत्त्वं राजस्तमश्चैव रक्षेन् नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतो वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षन् महालक्ष्मीर्भार्यां रक्षतु भैरवी ग्रन्थानां सुपथा रक्षेण मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विद्या सर्वतः स्थिता रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पद्मे कन्ना गच्छेतु यदीक्षेषो महात्मनं कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभस्य विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमेश्वर्यमतुलं प्राप्यस्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामे स्वपराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रियतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्ये स्वपराजितः जीवेत वर्ष शतं साग्रमपि मृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः अस्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजासोपदेशिका
सहजा कुलजा माला डाकिनी शाकिनी तथा अंतरिक्ष चरा घोड़ा डाकिन्यस्य महाबला ग्रहभूत पिशाचास्य यक्ष गंधर्व राक्षस ब्रह्म राक्षस बेताला कुसुमांडा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदय संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो विर्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डित भूतले जपेत सप्तशतीं चण्डी कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननम् तावत्तिष्ठति मेदिन्यां सन्तितिः पुत्र पौत्रके देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपेण शिवेन सह मोदते। ॐ इति देव्याः कवचं सम्पूर्णम्। ओम नमः चंडिकायै मार्कण्डेय उवाच ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभविद्राविधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चंडमुंड विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चंडमुंड विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि शुंभस्यैव निशुंभस्य ध्रुवाक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दितान्द्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि वशो देहि अचिन्त्य रूप चरिते सर्वशत्रु विनाशिने रूपं देहि जयं देहि यशो देहि विशो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि अस्तो बध्यो भक्तिपूर्वं तं चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्च्यन्ति भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि द्विस्ताङ्गनाशं विदेहि बलमोक्षकै रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुर शिरो रत्न निधृष्ट चरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशवन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्य दर्पण्ये चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र सन्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन सन्तुते देवी ससद्भक्त्यां सदाम्बिके
रूपं देहि जयं देहि यशो देहि विशो जहि हिमाचल सुतानाथ शंकुते परमेश्वरी रूपं देहि जयं देहि यशो देहि विशो जहि इंद्राणिपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि रूपं देहि जयं देहि विशो जय देहि यशो देहि विशो जहि देवी प्रचंड दौड़ दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि विशो जहि देवी प्रचंड देवी भक्त जनोद्वाम दत्तानंदोदयंबिके रूपं देहि जयं देहि यशो देहि विशो जहि पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं योर्गशंसारसागरस्य कुलोद्भवाम् इदं स्त्रोतं पठित्वा तु महा स्त्रोतं पठेन्नरः सतु सप्तशती संख्या वर्वाप्नोति सम्पदाम् ॐ इति देव्या अर्गला स्त्रोतं सम्पूर्णम् न मंत्रं नो यंत्रं तदपि जन जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि जन जाने स्तुति कथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्वतदनुसरणं क्लेशहरणं विधेरज्ञानेन द्रविण विरहेणालसतया विधेया शक्यत्वा तव चरणयोर्याच्युतिर्भूत् तदेतत् क्षन्तव्यम् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति विधेरज्ञानेन द्रविण विरहेणालसतया विधेया शक्यत्वा तव चरणयोर्याच्युतिर्भूत् तदेतत् क्षन्तव्यम् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति तीर्थेभ्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मात्सव तव चरण सेवा न रचिता न वा दत्तं देवी द्रविणमयि द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत्र कुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविध सेवा कुलतया मया पञ्चाशीतेरधिकमपनीते तु वयसि इदानीं चेन्मात्सव तव यदि कृपा नापि भविता निरालम्बो लम्बोदरजननि कन्यामि शरणं स्वपाको जलपाको भवति मधुपाकोपमगिरा निरातङ्को रङ्को विहरति चिरं कोटिकनकैः तवापरणे करणे विशति मनुबरने फलमिदं जनः को जानीते जननि जपनीयं जप विधो चिताभस्मालेपो गरलमस्नन्दि पटधरो जटाधारी कंठे भुजगपतिहारी पशुपतिः कपाली भूतेशो भजति जगदीश कपदमिं भवानी त्वत्पानी ग्रहण परिपाटी फलमिदं न मोक्षस्याकाङ्क्षा भव विभवाञ्छापि जन्मे न विज्ञानापेक्षा शशिमुखि सुखेच्छापि न पुनः अतस्त्वां संयाचे जननि जननं यातु मम वै मृगामि रुद्राणि शिव शिव भवानेति जपतः नाराधिता विधिना विविधोपचारैः
किं रूक्ष चिन्तन परर्न कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे दत्से कृपामुचितमं परं तवैव आपत्सु मग्नः अस्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि न चेष्टत्वं मम भावयेथा क्षुधातिर्षारता जननीं न स्मरन्ति जगदम्ब विचित्रमात्र किं परिपूर्णा करुणास्ति चेन्मयि अपराध परम्परा परं नहि माता समुपेक्षते सुतं मत्स्य महापात्री नास्ति पापग्नि त्वत्समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु।